ॐ मूर्धानं दिवो अरतिं पृथिव्या वैश्वानरमृताय जातमग्निं कविगुं सम्राजवति किञ्चनानामासन्नापात्रञ्जनयं तदेवाः उपयामगृहीतोऽस्यग्नये वैश्वानराय ध्रुवोऽसि ध्रुवक्षितिर्ध्रुवान ध्रुवतमोऽच्युतानामच्युतक्षित्तम एष ते योनिरग्नये वैश्वानराय ॐ मूर्धानं दिवो दिवो मूर्धानं दिवो अरतिमरतिं दिवो मूर्धानं दिवो अरतिं दिवो अरतिमरतिं दिवो अरतिं पृथिव्या अरतिं दिवो अरतिं पृथिव्याः अरतिं पृथिव्या अरतिमरतिं पृथिव्या वैश्वानरं पृथिव्या अरतिमरतिं पृथिव्या वैश्वानरं पृथिव्या वैश्वानरं पृथिव्या वैश्वानरमृताय वैश्वानरं पृथिव्या वैश्वानरमृताय वैश्वानरमृताय जातं जातमृताय वैश्वानरं वैश्वानरमृताय जातं जातमृताय जातमग्निमग्निं जातमृताय जातमग्निं जातमग्निम् अग्निमित्यग्निं कविगुं सम्राजं कविगुं सम्राजमतिथिगुं सम्राजं कविगुं सम्राजमतिथिं सम्राजमतिथिगुं सम्राजमतिथिं जनानामतिथिगुं सम्राजमतिथिं जनानां सम्राजमिति सम्राजम् अतिथिं जनानामतिथिमतिथिं जनानामासन्नासं जनानामतिथिमतिथिं जनानामासन् जनानामासन्नासं जनानामासन्नासं जनानामासन्ना पात्रमासन्नापात्रम् आपात्रमापात्रं जनयन्त पात्रं जनयन्त पात्रं जनयन्त देवा जनयन्त पात्रं जनयन्त देवाः जनयन्त देवा जनयन्त देवाः देवा इति देवाः उपयामगृहीतः वैश्वानराज ध्रुव वैश्वानराज ध्रुवः वैश्वानराज ध्रुव वैश्वानराज ध्रुवोऽस्यसि ध्रुव वैश्वानराज ध्रुवोऽसि ध्रुवोऽस्यसि ध्रुवोऽसि ध्रुवक्षितिरसि ध्रुवोऽसि ध्रुवक्षितिः असि ध्रुवक्षितिरस्यसि ध्रुवक्षितिर्ध्रुवाना ध्रुवक्षितिरस्यसि ध्रुवक्षितिर्ध्रुवाना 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 ध्रुवतमो ध्रुवाना ध्रुवक्षितिर्ध्रुवाना ध्रुवतमः ध्रुवक्षितिरिति ध्रुवक्षितिः ध्रुवाना ध्रुवतमो ध्रुवाना ध्रुवतमोच्युतानां ध्रुवतमो ध्रुवाना ध्रुवतमोच्युतानां
ध्रुवतमोच्युतानामच्युतानां ध्रुवतमोच्युतानामच्युतक्षित्तमोच्युतक्षित्तमोच्युतानां ध्रुवतमोच्युतानामच्युतक्षित्तमः ध्रुवतम इति ध्रुवतमः अच्युतानामच्युतक्षित्तमोच्युतक्षित्तमोच्युतानामच्युतानामच्युतक्षित्तम एष एषोऽच्युतक्षित्तमोच्युतानामच्युतानामच्युतक्षित्तम एषः अच्युतक्षित्तम एष एषोऽच्युतक्षित्तमोच्युतक्षित्तम एषते त एषोऽच्युतक्षित्तमोच्युतक्षित्तम एषते अच्युतक्षित्तम इत्यच्युतक्षित्तमः एषते त एष एषते योनिर्योनिस्त एष एषते योनिः ते योनिर्योनिस्ते ते योनिरग्नये ग्नये योनिस्ते ते योनिरग्नये योनिरग्नये ग्नये योनिर्योनिरग्नये पाग्नये योनिर्योनिरग्नये अग्नये पाग्नये ग्नये वैश्वानराज वैश्वानराज पाग्नये ग्नये वैश्वानराज वैश्वानराज वैश्वानराय वैश्वानराज वैश्वानरायेति वैश्वानराज अग्नेदीज्यतं बृहत् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् समिध्यमानो अध्वरे अग्निर्पावकैद्यः श्रोतिष्ठेषस्तमीमहे समिध्वो अग्न आहुत देवान यक्षिस्मध्वर पगुंहिह व्यवाडसि आजुहोतदुपस्यत अग्निं प्रयत्यध्वरे वृणीध्वगुंह व्यवाहनम् वंवरुण उत मित्रो अग्ने वां बध्नन्ति मतिभिर्वसिष्ठाः त्वेव सुदुषणानि सन्तु यूयं पात स्वस्तिभिः सदा नः हरिः ओम्।